नमः सर्वेभ्यः। अस्माकं न्यायवर्गे भवतां सर्वेषां स्वागतम्। गतवर्गे वायोः निरूपणं कृतम्। इदानीम् आकाशस्य निरूपणं क्रियते। शब्दगुणकम् आकाशं तच्चैकं विभु नित्यं च। दीपिकायाम् आकाशं लक्षयति शब्दगुणकम् इति। ननु आकाशमपि पृथ्व्यादिवत् नानाक्यं न इति आह तच्च एकम् इति। भेदे प्रमाणाभावात् इत्यर्थः। एकत्वादेव सर्वत्र शब्दोपलब्धेः विभुत्वम् अङ्गीकर्तव्यम् इत्यतः इति आह विभु इति। सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं, मूर्तत्वं परिचिन्नपरिमाणवत्वं क्रियावत्वं वा विभुत्वात् एव आत्मवत् नित्यम् इति आह नित्यं चेति। तर्हि इदानीम् आकाशस्य निरूपणं जायमानम् अस्ति। शब्दगुणकम् आकाशं तच्चैकं विभु नित्यं। तर्हि इदानीम् आकाशम् इत्युक्ते तत्र शब्दगुणकं, शब्दः गुणः यस्य तद् आकाशं। शब्दः इति एकः साधारणः गुणः यस्य अधिकरणमस्ति आकाशं। तर्हि अत्र शब्दः इति गुणः वर्तते, तस्य कश्चन आधारः भवति, आधारः अवश्यमेव भवेत्। तच्च आधारः पृथ्वी नास्ति, जलं नास्ति, तेजः नास्ति, वायुः नास्ति, अतः आकाशः इति किञ्चित् द्रव्यं तत्र अस्माभिः अङ्गीकर्तव्यं। तर्हि आकाशं लक्षयति शब्दगुणकम् इति। तर्हि ग्रन्थकारः आकाशस्य इतरभेदसाधकं लक्षणं वदति। इत्युक्ते पृथ्व्यादीनाम् अष्टद्रव्याणां मध्ये अन्यत्र कुत्रापि शब्दः नास्ति। शब्दः केवलम् आकाशे एव समवायसम्बन्धेन वर्तते, न अन्यत्र। अतः अत्र शब्दवत्वम् इति आकाशस्य लक्षणं। तर्हि शब्दः आकाशः तु एकम् इति पूर्वपक्षी पृच्छति। ननु आकाशमपि पृथ्व्यादिवत् नाना। तत्र पृथ्वी इति तु नाना वर्तते, यथा अस्माभिः पूर्वं दृष्टं, परन्तु अत्र आकाशः अपि नाना वर्तते वा इति चेत् न, तथा नास्ति। संख्यादृष्ट्या आकाशम् एकमेव। आकाशः इति पुल्लिङ्गशब्दः अपि अस्ति, नपुंसकलिङ्गे अपि अस्ति। आकाशम् एकमेव, न तु पृथ्वी जलतेजवत् तेजवायुवत् नाना। ओके, तर्हि किमर्थं नाना नास्ति इति चेत् भेदे प्रमाणाभावात्। यथा पृथ्वी इत्यत्र घटपटादिभेदेन अनेके प्रकाराः सन्ति, तथा आकाशः अपि अनेके प्रकाराः सन्ति वा आकाशे अपि। यथा घटाकाशः, मठाकाशः इत्यादयः भेदः इति चेत् आकाशः एकः एव। अत्र घटाकाशः, मठाकाशः इत्यादि सर्वं तु केवलम् उपाधिभेदः, तत् स्वाभाविकभेदः नास्ति। इत्युक्ते तत्र आकाशः अनेके वर्तते इति वक्तुम् आकाशः अनेके वर्तते इति वक्तुम् अत्र प्रमाणं नास्ति। भेदे प्रमाण अभवत्। आकाशस्य भेदं साधयितुं तत्र किमपि प्रत्यक्षं वा अनुमानं वा किमपि अन्यत् प्रमाणं नास्ति। अतः लाघवात् तत्र आकाशम् एकमेव इति अस्माभिः स्वीक्रियते। आकाशः विभुः। तर्हि विभुः इत्युक्ते तत्र सर्वव्यापी, सर्वगतत्वं विभुः। आकाशः सर्वत्र विद्यमानः अस्ति। एकत्वादेव सर्वत्र शब्दोपलब्धेः विभुत्वम् अङ्गीकर्तव्यम्। तर्हि यदि आकाशः एकः एव, तर्हि किम् अत्र काश्याम् उत्पन्नः शब्दः, मथुरायाम् उत्पन्नः शब्दः इति एवं सर्वत्र शब्दस्य प्रतीतिः कथं जायते इति चेत् आकाशस्य सर्वव्यापित्वं, विभुत्वम् अवश्यं मन्तव्यम्, अवश्यम् अस्माभिः स्वीकर्तव्यं। तर्हि विभुत्वं नाम सर्वद्रव्यसंयोगित्वं विभुत्वं। तर्हि सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वं। यथा
यथा घटपटादयः द्रव्याणि सन्ति, तैः सर्वैः मूर्तद्रव्यैः सह आकाशस्य संयोगः सर्वदा वर्तते। इत्युक्ते मूर्तद्रव्यम् इत्युक्ते यस्मिन् क्रिया वर्तते, यस्मिन् परिमाणवत्वं वर्तते, तदेव मूर्तत्वं। यथा पृथ्वी जल तेज वायु अनन्तरं मनः, एतानि सर्वाणि मूर्तद्रव्याणि सन्ति। यतोहि एतेषु क्रिया वर्तते, तर्हि एतैः सर्वैः मूर्तद्रव्यैः सह आकाशस्य संयोगः वर्तते। अतः विभुत्वं नाम सर्वमूर्तद्रव्यसंयोगित्वम्, आकाशे सर्वमूर्तद्रव्यसंयोगित्वं वर्तते। अतः आकाशः विभुपदार्थः। तर्हि मूर्तत्वं नाम किम् इति चेत्, मूर्तत्वं परिच्छिन्नपरिमाणवत्वं क्रियावत्वं वा। पृथ्वी जलं तेजः वायुः मनः इति एतानि पञ्चद्रव्याणि यानि सन्ति, एतानि सर्वाणि मूर्तद्रव्याणि। यतोहि एतेषां परिमाणं सीमितं, परिच्छिन्नं सीमितं वर्तते, अपि च एतेषु क्रिया अपि जायते, क्रिया अपि सम्भवति। एतैः सह सर्वैः सह आकाशः सम्बद्धः अस्ति। अतः आकाशः विभुपदार्थः। अनन्तरम् आकाशः नित्यः इति अपि अस्ति। तर्हि विभुत्वात् आत्मवत् नित्यम् इत्याह। तर्हि इदानीम् अनुमानप्रमाणं साध्यते। आकाशः नित्यः विभुत्वात् आत्मवत्। यथा आत्मा विभुत्वात् नित्यः, तद्वत् आकाशः अपि नित्यः। इत्युक्ते तत्र न्यायमतानुसारं द्रव्ये अवयवाः न सन्ति, अवयवैः विना वर्तते यद् द्रव्यं। तथा च यस्य परममहत् परिमाणं वर्तते, विभुपरिमाणं वर्तते, तस्य नाशः अथवा जननं न सम्भवति। अतः आकाशः नित्यः अस्ति। तत्र आकाशे अवयवाः न सन्ति, आकाशे परममहत् परिमाणं वर्तते। अतः आकाशः नित्यः विभुत्वात्। यथा आत्मा विभुपदार्थः अस्ति, सर्वत्र वर्तते, आत्मा नित्यः पदार्थः, तस्य नाशः नास्ति, जननं नास्ति। एवम् आकाशः अपि नित्यपदार्थः इति अत्र उक्तम् अस्ति। तर्हि इदानीं यद्यपि आकाशः एकः एव, तथापि घटाकाशः मठाकाशः इति व्यवहारः तु केवलं व्यवहारार्थम् अस्ति। उपाधिना एतादृशभेदः क्रियते, वस्तुतः आकाशः एकः एव। तर्हि अनेन किं जायते इति चेत्, आकाशं नाम तद्द्रव्यं यस्य गुणः शब्दः अस्ति, यद् एकमेव अस्ति, यद् सर्वव्यापी विभुः अस्ति, नित्यं च वर्तते इति दीपिकायाम् आकाशस्य निरूपणं जातम्। इतः अग्रिमवर्गे पश्यामः। धन्यवादः, नमस्कारः।